श्रीगुरुभ्यो नमः। हरिः ओम्। अथ याजुषपैतृमेदिकप्रयोगः। ಪೈತೃಮೇದಿಕ ಸಂಸ್ಕಾರದಲ್ಲಿ ಬರತಕ್ಕಂತಹ ಮಂತ್ರಗಳು. ಓಂ ಪವಿತ್ರವಂತಃ ಪರಿವಾಜಮಾಸತೆ. ಓಂ ಪವಿತ್ರವಂತಃ ಪರಿವಾಜಮಾಸತೆ. ಪಿತೈಷಾಂ ಪ್ರತ್ನೋ ಅಭಿರಕ್ಷತಿ ವ್ರತಂ. पितैषां प्रत्नो अभिरक्षति व्रतम्. महः समुद्रं वरुणस्तिरोदधे. महः समुद्रं वरुणस्तिरोदधे. धीरा इच्छेकुर्धरुणेश्वरभम्. धीरा इच्छेकुर्धरुणेश्वारभम्. पवित्रं ते विततं ब्रह्मणस्पति. पवित्रं ते विततं ब्रह्मणस्पते. प्रभुर्गात्राणि पर्येषि विश्वतः. प्रभुर्गात्राणि पर्येषि विश्वतः. अतप्ततनूर्न तदामो अश्नुते. अतप्ततनूर्न तदामो अश्नुते. श्रुता स इद्वहन्तस्तत्समाशत. श्रुता स इद्वहन्तस्तत्समाशत. ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातना. ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन. महेरणाय चक्षसे. महेरणाय चक्षसे. यो वः शिवतमो रसस्तस्य भाजयते नः. यो वः शिवतमो रसस्तस्य भाजयते हनः. उषतीरिव मातरः. शतीरिव मातरः. तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ. तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ. आपो जनयथा च नः. आपो जनयथा च नः. तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि. तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि. धियो यो नः प्रचोदयात्. धियो यो नः प्रचोदयात्. गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं. गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम्. ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्. ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्. आप्यायस्व समेदुते विश्वतः सोमवृष्णियम्. आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम्. भवावाजस्य सङ्गथे. भवावाजस्य सङ्गथे. दधिक्रावुन्नो अकारिषं जिष्णोरश्वस्य भाजिनः. दधिक्रावण्णो अकारिशं जिष्णोरश्वस्य वाजिनः. सुरभिनो मुखाकरत्प्रण आयुगुंशितारिषत्. सुरभिनो मुखाकरत्प्रण आयोगुंसितारिषत्. शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितोत्पुना त्वच्छिद्रे न पवित्रे न वसो सूर्यस्य रश्मिभिः. शुक्रमसि ज्योतिरसि तेजोसि देवो वः सवितोत्पुना त्वच्छिद्रेण
पवित्रेण वसोः सूर्यस्य रश्मिभिः देवस्य त्वा सवितुः प्रसवी देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्याम् अश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् पूष्णो हस्ताभ्याम् देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्याम् पूष्णो हस्ताभ्याम् पुनर्मनः पुनरायुर्म आगात् पुनश्चक्षुः पुनः श्रोत्रं म आगात् पुनः प्राणः पुनराकूतं म आगात् पुनश्चित्तं पुनराधीतं म आगात् पुनर्मनः पुनरायुर्म आगात् पुनश्चक्षुः पुनः श्रोत्रं म आगात् पुनः प्राणः पुनराकूतं म आगात् पुनश्चित्तं पुनराधीतं म आगात् वैश्वानरो मे दब्धस्तनूपा अवबाधतां दुरितानि विश्वा वैश्वानरो मे दब्धस्तनूपा अवबाधतां दुरितानि विश्वा सर्वस्य प्रतिशीवरी भूमिस्त्वोपस्थ आधिता सर्वस्य प्रतिशीवरी भूमिस्त्वोपस्थ आधिता स्योनास्मै सुषदा भव यच्छास्मै शर्म सप्रथाः स्योनास्मै सुषदा भव यच्छास्मै शर्म सप्रथाः सर्वस्य प्रतिशीवरी भूमिस्त्वोपस्थ आधिता सर्वस्य प्रतिशीवरी भूमिस्त्वोपस्थ आधिता स्योनास्यै सुषदा भव यच्छास्मै चर्म सप्रथाः योनास्यै सुषदा भव यच्छास्मै शर्म सप्रथाः स्योनास्यै सुषदा भव यच्छास्यै शर्म सप्रथाः योनास्यै सुषदा भव यच्छास्यै शर्म सप्रथाः ॐ ब्रह्मविदा आप्नोति परम् ॐ ब्रह्मविदा आप्नोति परम् तदेशाभ्युक्ता तदेशाभ्युक्ता सत्यं ज्ञानम् अनन्तं ब्रह्म सत्यं ज्ञानम् अनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामांसः सोऽश्नुते सर्वान् कामांसः ब्रह्मणा विपश्चितीति ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मात् आत्मन आकाशः सम्भूतः तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः आकाशाद्वायुः वायोरग्निः वायोरग्निः अग्नेरापः अग्नेरापः अद्भ्यः पृथिवी अद्भ्यः पृथिवी दिव्या ओषधयः पृथिव्या ओषधयः ओषधीभ्यः
ओषधीभ्योऽन्नम् ओषधीभ्योऽन्नम् अन्नात् पुरुषः अन्नात् पुरुषः स वा एष पुरुषो नरसमयः स वा एष पुरुषो नरसमयः तस्येदम् एव शिरः तस्येदमेव शिरः अयं दक्षिणपक्षः अयं दक्षिणः पक्षः अयम् उत्तरपक्षः अयम् उत्तरः पक्षः अयम् आत्मा अयम् आत्मा इदं पुच्छं प्रतिष्ठा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति तदप्येष श्लोको भवति भृगुर्वै वारुणिः भृगुर्वै वारुणिः वरुणं पितरम् उपससार वरुणं पितरम् उपससार अधीः भगवो ब्रह्मेति अधीः भगवो ब्रह्मेति तस्मा एतत् प्रोवाच तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचम् इति अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच तगुंहोवाच यतो वा इमानि भूतानि जायन्ते यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्विजिज्ञासस्व तद्ब्रह्मेति तद्ब्रह्मेति सतपोतप्यत सतपोतप्यत सतपस्तप्त्वा सतपस्तप्त्वा आयुषः प्राणगुं सन्तनु आयुषः प्राणगुं सन्तनु प्राणात् अपानगुं सन्तनु प्राणादपानगुं सन्तनु अपानात् व्यानगुं सन्तनु अपानाद्व्यानगुं सन्तनु व्यानात् चक्षुः सन्तनु ध्यानाच्चक्षुः सन्तनु चक्षुषश्रोत्रगुं सन्तनु चक्षुषश्रोत्रगुं सन्तनु श्रोत्रान्मनः सन्तनु श्रोत्रान्मनः सन्तनु मनसो वाचगुं सन्तनु मनसो वाचगुं सन्तनु वाच आत्मानगुं सन्तनु वाच आत्मानगुं सन्तनु आत्मनः पृथिवीगुं सन्तनु आत्मनः पृथिवीगुं सन्तनु पृथिव्या अन्तरिक्षगुं सन्तनु पृथिव्या अन्तरिक्षगुं सन्तनु अन्तरिक्षात् दिवगुं सन्तनु अन्तरिक्षाद्दिवगुं सन्तनु दिवः सुवः सन्तनु दिवः सुवः सन्तनु हरिः ॐ तत्सत् कृष्णार्पणमस्तु।